नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। एवं मे सुतं एकं समयं भगवा वाराणस्यां विहरति इसिपत्ने निगदाये। तत्र को भगवा पंचवग्ये भिक्खु आमन्तेसि। द्वे मे भिक्खवे अन्तापब्जितेन न सेवितव्या योचायं कामेषु कामसु कल्लिकानुयोगो। हीनो गम्मो पोतुज्जनिको अनरियो अनत्थ संहितो। योचायं अत्थ किल मतानुयोगो। दुःखो अनरियो अनत्थ संहितो। एते ते भिक्खवे उभो अन्ते अनुपगम्य मज्जिमा पटिपदा। तथागतेन अभिसम्बुद्धा। चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय सम्बोधाय निब्बानाय संवत्ति। कतमाच सा भिक्खवे मज्जिमा पटिपदा। तथागतेन अभिसम्बुद्धा। चक्षुकर्णी ज्ञानकर्णी उपसमाय अभिज्ञाय सम्बोधाय निब्बानाय संवत्ति। अयमेव अरियो अट्टाङ्गिको मग्गो सीयतीदं सम्मादिट्ठि
දිට්ඨි සම්මා සංකප්පෝ සම්මා වාචා සම්මා කම්මන්තෝ සම්මා ආජීවෝ සම්මා වායාමෝ සම්මා සති සම්මා සමාධි අයං කෝසා භික්ඛවේ මජ්ක්‍ධිමා පටිපදා තථාගතේන අභිසම්බුද්ධා චක්ඛුකරණී ඥානකරණී උපසමාය අභිඤ්ඤාය සම්බෝධාය නිබ්බානාය සංවත්තති ඉදං කෝපන භික්ඛවේ දුක්ඛං අරිය සත්‍යං ජාතිපි දුක්ඛා ජරාපි දුක්ඛා ව්‍යාධිපි දුක්ඛෝ මරණම්පි දුක්ඛං අප්පියේහි සම්පයෝගෝ දුක්ඛෝ පියේහි විප්පයෝගෝ දුක්ඛෝ යං පිච්ඡං න ලභති තම්පි දුක්ඛං සංකිත්තේන පංචුපාදානස්කන්ධා දුක්ඛා ඉදං කෝපන භික්ඛවේ දුක්ඛ සමුදයං අරිය සත්‍යං යායං තණ්හා පොනෝ භවිකා නන්දිරාග සහගතා තත්‍ර තත්‍රාභිනන්දිනී සියතිදං කාමතණ්හා භවතණ්හා විභවතණ්හා ඉදං කෝපන භික්ඛවේ දුක්ඛ නිරෝධං අරිය සත්‍යං යෝ තස්සායේව තණ්හාය අශේෂ විරාග නිරෝධෝ චාගෝ පටිනිස්සග්ගෝ මුත්ති අනාලයෝ ඉදං කෝපන භික්ඛවේ
दुःख निरोधगामिनी पटिपदा हरिय सच्चं अयमेव अरियो अट्ठङ्गिको मग्घो सेयतीदं सम्मादिट्ठी सम्मा संकप्पो सम्मा वाचा सम्मा कम्मन्तो सम्मा आजीवो सम्मा वायामो सम्मा सति सम्मा समाधि इदं दुःखं हर्य सच्चन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि संकोपनिदं दुःखं हर्य सच्चं परिज्ञेयन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि तंकोपनिदं दुःखं हर्य सच्चं परिज्ञातन्ति मे भिक्खवे पुब्बे अननुस्सुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विद्या उदपादि आलोको उदपादि
ඉදං දුක්ඛ සමුදයං අරිය සච්ඡන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්ඛුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විඤ්ඤා උදපාදි ආලෝකෝ උදපාදි සංකෝ පනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්ඛුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විඤ්ඤා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ සමුදයං අරිය සත්‍යං පහීනන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්ඛුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විඤ්ඤා උදපාදි ආලෝකෝ උදපාදි ඉදං දුක්ඛ නිරෝධං අරිය සච්ඡන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්ඛුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විඤ්ඤා උදපාදි ආලෝකෝ උදපාදි තංකෝපනිදං දුක්ඛ නිරෝධං ආරිය සත්‍යං සච්චිකාතබ්බන්ති මේ භික්ඛවේ පුබ්බේ අනනුස්සතේසු ධම්මේසු චක්ඛුං උදපාදි ඥානං උදපාදි පඤ්ඤා උදපාදි විඤ්ඤා උදපාදි
आलोको उदपादि तंकोपनिदं दुःखनिरोधं आर्य सच्चं सच्चिकतन्ति मे भिक्खवे पुब्बे अननुसुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विज्ञा उदपादि आलोको उदपादि इदं दुःखनिरोध गामिनी पटिपदा आर्य सच्चन्ति मे भिक्खवे पुब्बे अननुसुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विज्ञा उदपादि आलोको उदपादि तंकोपनिदं दुःखनिरोधगामिनी पटिपदा आर्य सच्चं भावे तब्बन्ति मे भिक्खवे पुब्बे अननुसुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विज्ञा उदपादि आलोको उदपादि तंकोपनिदं दुःखनिरोधगामिनी पटिपदा आर्य सच्चं भावितन्ति मे भिक्खवे पुब्बे अननुसुतेषु धम्मेषु चक्कुं उदपादि ज्ञानं उदपादि पञ्ञा उदपादि विज्ञा उदपादि आलोको उदपादि यावकी वञ्च मे भिक्खवे इमेषु चतुषु आर्य सच्चेषु एवन्ति परिवर्तं द्वादशाकारं यथा भूतं ज्ञानदर्शनं न सुविशुद्धं अहोसि नेवतावाहं भिक्खवे सदैव के लोके समारके सब्रह्म के सत्समनः ब्राह्मणिया भजाय सदैव मनुष्याय
अनुत्तरं सम्मा सम्बुद्धिं अभिसम्बुद्धो पच्चन्यासिं यतो च घूमे भिक्खवे इमेषु चतुषु आर्यसत्येषु एवन्ति परिवर्तं द्वादशाकारं यथा भूतं ज्ञानदर्शनं सुविशुद्धं अहोसि अताहं भिक्खवे सदेवके लोके समारके सब्रह्मके सत्समनः ब्राह्मणिया पजाय सदेव मनुष्याय अनुत्तरं सम्मा सम्बुद्धिं अभिसम्बुद्धो पच्चन्यासिं ज्ञानञ्च पनमेदर्शनम् उदपादि अकुप्पामे चेतो विमुक्ति अयमन्तिमा जाति नत्तिदानी पुनः भवति इदमवोच भगवान् आत्मना पञ्चवज्ञा भिक्खु भगवतो भासितं अभिनन्दन्ति इमस्मिञ्च पनवेयाकरणस्मिन् भञ्जमाने आयस्मतो कुण्डन्यस्य विरजं वीतमलं धम्मचक्कुम् उदपादि यं किञ्चि समुदयधम्मं सब्बं तं निरोध धम्मन्ति भवति ते च पन भगवता धम्मचक्रे भूमा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां ईशिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् भूमानं देवानं सद्दं सुत्वा चातुं महाराजिका
देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मानेन वा ब्रह्मणा वा केनचिवा लोकस्मिन् चातुं महाराजिकानं देवानं सद्दं सुत्वा तावतीं सा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् तावतीं सानं देवानं सद्दं सुत्वा यामा देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् यामानं देवानं सद्दं सुत्वा तुसिता देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मानेन वा ब्रह्मणा वा केनचिवा लोकस्मिन् तुसितानं देवानं सद्दं सुत्वा निम्मानरति देवा सद्मनुस्सावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा
देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् निम्मानरतीनां देवानां सद्दं सुत्वा परनिम्मितवसवत्तिनो देवा सद्मनुसावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परनिम्मितवसवत्तीनां देवानां सद्दं सुत्वा ब्रह्मपारिसज्जा देवा सद्मनुसावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ब्रह्मपारिसज्जानां देवानां सद्दं सुत्वा ब्रह्मपुरोहिता देवा सद्मनुसावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् ब्रह्मपुरोहितानां देवानां सद्दं सुत्वा महाब्रह्मा देवा सद्मनुसावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् महाब्रह्माणं देवानां सद्दं सुत्वा परित्ताभा देवा सद्मनुसावेषु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये
अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परित्ताबानं देवानां सद्दं सुत्वा अपमानबादेवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानभानं देवानां सद्दं सुत्वा आभस्सरा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् आभस्सरानं देवानां सद्दं सुत्वा परित्तशुभा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् परित्तशुभानं देवानां सद्दं सुत्वा अपमानशुभा देवा सद्मनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवत्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अपमानशुभानं देवानां सद्दं सुत्वा शुभखिन्नका देवा सद्मनुसावेसु
एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितम् अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् सुबकिन्हकानां देवानां सद्दं सुत्वा वेहप्पला देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् वेहप्पलानां देवानां सद्दं सुत्वा अविहा देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितम् अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अविहानं देवानं सद्दं सुत्वा अतप्पा देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् अतप्पानं देवानं सद्दं सुत्वा सुदस्सा देवा सद्दमनुसावे एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्तियं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् सुदस्सानं देवानं सद्दं सुत्वा सुदस्सी देवा सद्दमनुसावे
एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् सुदस्सेनं देवानं सद्दं सुत्वा अकनिष्ठका देवा सद्दमनुसावेसु एतं भगवता वाराणस्यां इसिपत्ने मिगदाये अनुत्तरं धम्मचक्रं पवर्तितं अपतिवत्यं समनेन वा ब्राह्मणेन वा देवेन वा मारेण वा ब्रह्मणा वा केनचिवा लोकस्मिन् इतिहतेन खनेन तेन मुहूर्तेन याव ब्रह्मलोका सद्दो अभुगच्छि अयञ्च दशसहस्री लोकधातु संकम्पी संपकम्पी संपवेदी अपमानो च उलारो ओभासो लोके पातुर्होसि अतिकम्म देवानं देवानु भावन्ति अतको भगवा उदानं उदानेसि अन्यासिवत भो कुण्डन्यो अन्यासिवत भो कुण्डन्योति इति हिदं आयस्मतो कुण्डन्यस्य अन्या कुण्डन्यो त्वेव नाम अहो